पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं कर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न। पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न। पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संभेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संभेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संभेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संभेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संभेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संभेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संभेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न। पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न। पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संभेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संभेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संभेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संभेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संभेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संभेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संभेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः। न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्। पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम्।